ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಸ್ಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅದ್ಯತನ ಶ್ಲೋಕಃ ಅತ್ರ ಯುಷ್ಮಾಕಂ ಪುರತಃ. ಶುಕ್ಲಾಂಬರಧರಂ ವಿಷ್ಣುಂ ಶಶಿವರ್ಣಂ ಚತುರ್ಭುಜಂ ಪ್ರಸನ್ನವದನಂ ಧ್ಯಾಯೇತ್ ಸರ್ವವಿಘ್ನೋಪಶಾಂತಯೇ. ಅಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಪದಚ್ಛೇದಂ ಜಾನೇಮಃ. ಶುಕ್ಲಾಂಬರಧರಂ, ಶುಕ್ಲ ಅಂಬರಧರಂ, ವಿಷ್ಣುಂ ಶಶಿವರ್ಣಂ ಚತುರ್ಭುಜಂ ಪ್ರಸನ್ನವದನಂ ಧ್ಯಾಯೇತ್ ಸರ್ವವಿಘ್ನೋಪಶಾಂತಯೇ. ಸರ್ವವಿಘ್ನ ಉಪಶಾಂತಯೇ. ಅರ್ಥಾನುಗುಣಂ ಏತಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಅನ್ವಯಃ ಏವಂ ಭವೇತ್. ಸರ್ವವಿಘ್ನೋಪಶಾಂತಯೇ ಶುಕ್ಲಾಂಬರಧರಂ ವಿಷ್ಣುಂ ಶಶಿವರ್ಣಂ ಚತುರ್ಭುಜಂ ಪ್ರಸನ್ನವದನಂ ಧ್ಯಾಯೇತ್. ಏತಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಸಂಸ್ಕೃತಾರ್ಥಃ एवं विद्यते. तादृशं भावं ज्ञात्वा वयं श्लोकपठनं कुर्मः. प्रथमं भावं जानीमः. अत्र भगवतः प्रार्थना अस्ति, सर्वविघ्नोपशान्तये. अस्माकं कार्येषु सदापि विघ्नाः आगच्छन्ति. तादृशानां विघ्नानाम् उपशान्तये निवारणार्थम् अहं भगवन्तं ध्यायामि. सः पुनः कीदृशः? शुक्लांबरधरः वर्तते. शुक्लम् अंबरं यः धरति तादृशः शुक्लांबरधरः अस्ति. तम् अहं ध्यायामि. पुनश्च विष्णुः यः सर्वव्यापकः अस्ति, सर्वत्र सः विद्यते, तादृशं भगवन्तम् अहं ध्यायामि. पुनश्च शशिवर्णः, शशिनः वर्णः यस्य, तादृशस्य भगवतः यः शुक्लवर्णेन राजते, तादृशः भगवान् यः अस्ति तं ध्यायेत्. अहं ध्यायामि, सर्वः ध्यायेत्. पुनश्च सः कीदृशः? चतुर्भुजः, चत्वारः भुजाः यस्य, तादृशः चतुर्बाहुयुक्तः, चतुर्बाहुसमन्वितः अस्ति. तादृशं भगवन्तम् अहं स्मरामि अथवा ध्यायामि. अन्यच्च प्रसन्नवदनः अस्ति. प्रसन्नं वदनं यस्य सः, तादृशः भवति भगवान्. प्रसन्नवदनः अस्ति, प्रशान्तमुखः अस्ति. तादृशं भगवन्तं ध्यायेत्. सर्वः अपि ध्यायेत्. किमर्थं? सर्वविघ्नोपशान्तये ध्यायेत्. वयं सर्वेपि ध्यायामः. अत्र कश्चन भगवान् यः विघ्ननिवारकः, सर्वव्यापकः, प्रसन्नवदनः अस्ति, तादृशस्य प्रार्थना कृता वर्तते. भगवान् एकः एव, यः कोऽपि भवितुं शक्नोति, येन केन नाम्नापि भवितुं शक्नोति. अयं श्लोकः अनुष्टुप् छन्दसि विद्यते. एतस्य गानं करवाम. शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. एतादृशम् अन्यमेकं श्लोकं स्वीकृत्य पुनरागमिष्यामि. तावत्पर्यन्तं शुभमस्तु. धन्यवादः.